जनरल विपिन रावतस्य तद्भार्यायाः अन्येषां च पार्थिवशरीराणि सैन्यचिकित्सालये स्थापितानि अद्य नवदेहलीम् आनीयन्ते। रक्षामन्त्री राजनाथ सिंहः उदग्रयानदुर्घटनायाम् अद्य संसदि वक्तव्यं प्रस्तोष्यति। रक्षा प्रमुखस्य निधनेन अशेषे हि देशे शोकसंवेदना। दुर्घटनायां जनरल विपिन रावतः, तस्य पत्नी मधुलिका रावतः, अन्ये 11 वीराश्च दिवंगताः। समस्तेऽपि देशे पक्षविपक्षिणः सामान्यजनाश्च वायुयान दुर्घटनायां दिवंगतेभ्यः जनरल रावत प्रभृतिभ्यो दुःखं प्रकटयन्ति। तत्रैव राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमंत्री, रक्षामंत्री च प्रमुख रक्षाध्यक्षस्य जनरल विपिन रावतस्य मृत्यौ शोकं व्यक्तीकृतवन्तः। रक्षा प्रमुखस्य जनरल विपिन रावतस्य निधनानन्तरं प्रधानमन्त्रिणः आध्यक्षे सुरक्षा संबद्ध मंत्रिपरिषदः उपवेशनं समाचरितम्। उपवेशने गृहमंत्री अमित शाहः, रक्षामंत्री राजनाथ सिंहः, विदेशमंत्री एस जयशंकरः, वित्तमंत्री निर्मला सीतारमणः, राष्ट्रीय सुरक्षा संवर्धः अजीत डोभालश्च सम्मिलिताः अभवन्। प्रधानमंत्री ग्राम्य आवास योजनया अग्रिम 3 वर्ष यावत् सततं प्रवर्तयिष्यते। एतत् सम्बद्धात्मकः निर्णयः केन्द्रीय मन्त्रिपरिषदा गतदिने गृहीतः। एतस्य योजनायै समेत्य 95 लक्षाधिकः 2 कोटि लक्ष्यं निर्धारितम्। भारतीय क्रिकेट दले नायकचयनमभिलक्ष्य नैकानि परिवर्तनानि दरीदृष्टानि। चयनकर्तृभिः गतदिने दक्षिण अफ्रीकां विरुध्य भारतीय दलं समुद्घोषितम्। सम्प्रति रोहित शर्मा भारतीय दलस्य एकदिवसीय प्रारूपाय 20-20 प्रारूपाय च नायकत्वेन चितः। अभिवादये, अहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथेदानीं वार्ताः विशदय। जनरल विपिन रावतस्य तद्भार्यायाः अन्येषां च पार्थिवशरीराणि सैन्यचिकित्सालये स्थापनानि अद्य नवदेहलीम् आनीयन्ते। ध्यातव्यं यत् कोयम्बटूरस्य पार्श्वस्थ सुलूर वायुसेना संस्थात्रा नीलगिरी जनपदस्थित वेलिंगटन रक्षा अकादमीं गच्छति MI-17V5 वायुयाने चतुश्चालक दल सदस्ययुक्ताः 14 जनाः आसन्। एषु 14सु विपिन रावतं, मधुलिका रावतं च अतिरिच्य लांस नायक विवेक कुमारः, नायक गुरुसेवक सिंह, लांस नायक बी साई तेजा, नायक जितेंद्र कुमारः, लेफ्टिनेंट कर्नल हरजिंदर सिंह, ब्रिगेडियर LS लीडर, हवलदार सत्पालः आदयः आसन्। तद्वायुयानं वेलिंगटन रक्षा अकादम्याः प्रायः 10 किलोमीटर परिमित प्रागेव कुन्नूरस्य अरण्यक्षेत्रे दुर्घटनाग्रस्तम् अभवत्, यस्यां 13 जनाः दिवंगताः। वायुयानसेनया एतत् दुःखद घटना भरिता सूचना सायं 6:30 वादने प्रायः ट्वीट सन्देशेन कृता। स्थानीयजनानाम् अनुसारेण यदा वायुयान दुर्घटना अभवत् तदा तत्र अतिनिहारः आसीत्। तदैव एकं तीव्रीभूतध्वनिना अग्निपिण्डम् अदृश्यत। घटनास्थले नैके व्रणिताः अवलोकिताः, चिकित्सालयं च ते प्रापिताः। तत्रैव वायुसेनया सूचना दत्ता यद् वायुयानसञ्चालकः कैप्टन वरुण सिंहः वेलिंगटन सेना चिकित्सालये उपचर्यते। वायुयान दुर्घटना विषये रक्षा मंत्री राजनाथ सिंहः अद्य संसदि वदिष्यति। समस्तेऽपि देशे पक्षविपक्षिणः सामान्यजनाश्च वायुयान दुर्घटनायां दिवंगतेभ्यः जनरल रावत प्रभृतिभ्यो दुःखं प्रकटयन्ति। तत्रैव राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमंत्री, रक्षामंत्री च प्रमुख रक्षाध्यक्षस्य जनरल विपिन रावतस्य मृत्यौ शोकं व्यक्तीकृतवन्तः। राष्ट्रपति रामनाथ कोविंदः ट्वीट माध्यमेन कथितवान् यत् जनरल रावतस्य तद्भार्यायाश्च असामयिक मृत्युः मां महद्दुःखं गमयति। तेन उक्तं यद् राष्ट्रेण स्ववीरसत्पुत्रेभ्यः एकोऽद्य लोपितः। अमुना मातृभूमिम् आचतुर्दशकं स्वसेवया प्रधानमंत्री अपि ट्वीट माध्यमेन लिखितवान्
यदहम् अद्य तमिलनाडौ जातया वायुयानदुर्घटनया दुःखितोऽस्मि, यस्याम् अस्माभिः जनरल् विपिन् रावतः तस्य पत्नी सशस्त्रबलकर्मिणश्च विलोपिताः। ते पूर्णनिष्ठया भारतं सेवितवन्तः। मदीयाः भावनाः वीरपरिवारैः सह सन्ति। उपराष्ट्रपतिः एम वेंकैया नायडू तस्य कृते शोकं व्यक्तीकुर्वन् ट्वीट् सन्देशेन प्राह यदसौ प्रमुखरक्षाध्यक्षस्य रावतस्य तस्य भार्यायाश्च मधुलिका रावतस्य सशस्त्रबलस्य वरिष्ठाधिकारिणां च विमानदुर्घटनया मृत्युना हृदयं तस्य विदीर्णम्। अनेन हि देशरक्षायाः क्षमतां सुदृढां कर्तुं राष्ट्रियसुरक्षां सशक्तां च विधातुं महान् प्रयासः विहितः। रक्षामंत्री राजनाथ सिंहेन जनरल बिपिन रावतस्य मृत्यौ गभीरः शोको व्यक्तः। एकस्मिन् सन्देशे तेन कथितं यत् विमानदुर्घटनायां प्रमुखरक्षाध्यक्ष जनरल बिपिन रावतस्य असामयिक मृत्युः अत्यन्तः दुर्भाग्यपूर्णः अस्ति, यद्धि देशाय सशस्त्रबलाय चापूरणीयः क्षतिः अस्ति। बिपिन रावत निधनमुपलक्ष्य सूचना प्रसारण मंत्री अनुराग ठाकुरः गभीरां स्वसंवेदनां प्रकटितवान्। असौ ट्वीट माध्यमेन प्रोक्तवान् यद् रक्षा प्रमुखस्य बिपिन रावतस्य निधनेन अतीव दुःखितोऽस्मि। रक्षा प्रमुखः बिपिन रावतः देशसेवायै समर्पितः आसीत्। भारतस्य रक्षाक्षेत्रे तस्य महत्वपूर्णं योगदानं सदैव संस्मरिष्यते। रक्षा प्रमुखस्य जनरल बिपिन रावतस्य निधनानन्तरं प्रधानमन्त्रिणः आध्यक्षे सुरक्षा संबद्ध मन्त्रिपरिषदः उपवेशनं समाचरितम्। उपवेशने गृहमन्त्री अमित शाहः, रक्षामन्त्री राजनाथ सिंहः, विदेशमन्त्री एस जयशंकरः, वित्तमन्त्री निर्मला सीतारमणः, राष्ट्रियसुरक्षा सम्मर्दश्च अजीत डोभालः सम्मिलिताः अभवन्। रक्षा सेना प्रमुखस्य निधनान्ते तद्गेहे शोकम् अव्यक्तीकरणाय नैके जनाः गतवन्तः। जनरल रावतस्य वायुयानदुर्घटनायाः सूचनान्ते रक्षामन्त्री राजनाथ सिंहः ह्यः देहली स्थितं रावतगृहं संगम्य तत्परिजनैः अमिलत्। एतदतिरिच्य आर्मी चीफ एम नरवणे अपि विपिन रावत गृहं गत्वा परिजनैः सह अमिलत्। तेभ्यः स्वसंवेदनाः व्यक्तीकृतवान्। भारतीय वायुसैन्य विभागेन रक्षाक्षेत्र प्रमुखस्य जनरल बिपिन रावतस्य आकस्मिक निधनम् अभिलक्ष्य गभीरः शोकः प्रकटितः। वायुसैन्यद्वारा प्रसारिते एकस्मिन् वक्तव्ये निगदितं यत् जनरल एम नरवणे भारतीय सैन्य विभाग दुर्भागस्य पूर्णघटनायां दुःखितः अस्ति। दुर्घटनायाः जनरल बिपिन रावतः, श्रीमती मधुलिका रावतः अन्यै च 11 सैन्यवीराः वीरगतिं प्राप्तवन्तः। एतां दुर्घटनामभिलक्ष्य वायुसैन्यविभागः गभीरं शोकं प्रकटयति। भारतस्य प्रथमः भारतीयसैन्यस्य च आधुनिकीकरणाय दृढः कल्पितः सः आसीत्। भारतीयसैन्यस्य आधुनिकीकरणाय कल्पितः असौ स्वदेशीकरणाय प्रोत्साहनाय च महत्वपूर्णां भूमिकां निभालितवान्। एतदतिरिच्यापि विमानस्य अन्ये 11 वीराः सैन्यक्षेत्रे सदैव संस्मरिष्यन्ते। सैन्य परंपरानुसारेण तैः सदैव कर्तव्यपालनं विहितम्। रक्षाक्षेत्र प्रमुखस्य निधनम् अभिलक्ष्य लोकसभायां नेता प्रतिपक्षः अधीर रंजन चौधरी शोकं प्रकटितवान्। तत्रैव उत्तराखण्डस्य मुख्यमंत्री अपि पुष्कर सिंह धामी भावात्मक सन्देशमाध्यमेन शोकं प्रकटितवान्। उत्तराखंड शासनेन 3 दिवसीयः शासकीयः शोकः अपि समुद्घोषितः। हमारे लिए बहुत बड़े दुख हमारे सामने आया है और बहुत हमारी अपूर्णीय क्षति हुई है। जनरल बिपिन रावत जी के जाने से उनकी मृत्यु का जैसे संदेश मिला है, सारे उत्तराखंड वासी, पूरे भारतवासी सब बहुत दुखी हैं। केन्द्रीय वित्तकोषस्य मौद्रिकनीति समीक्षाम् अभिलक्ष्य 3 दिवसीयम् उपवेशनं विगतदिने सम्पन्नम्। केन्द्रीय वित्तकोष प्रमुखस्य शक्तिकान्त दासस्य आध्यक्षे सम्पन्ने एतस्मिन् उपवेशने अर्थव्यवस्थायाः विभिन्नेषु क्षेत्रेषु विचारविमर्शो विहितः।
वर्तमानपरिस्थितिमालक्ष्य नीतिगतव्यवस्था यथावदेव भविष्यति एषः निर्णयः गृहीतः, अर्थात् कुशीदमितिः न परिवर्तिता भविष्यति। मौद्रिकनीतिः समित्या सर्वसम्मत्या एते निर्णयाः गृहीताः। On an assessment of the macroeconomic situation and outlook, the MPC voted unanimously to maintain the status quo with regard to the policy repo rate, and by a majority of 5:1 to retain the accommodative policy stance. Consequently, the policy repo rate remains unchanged at 4%, and the stance remains accommodative as long as necessary to revive and sustain growth on a durable basis and continue to mitigate the impact of COVID-19 on the economy while ensuring that inflation remains within the target going forward. The marginal standing facility, that is MSF rate, and the bank rate remain unchanged at 4.25%. The reverse repo rate also remains unchanged at 3.35%. संसदः सदनद्वयस्यापि कार्यान्वयनं निलम्बनप्रकरणं समेत्य नूतनकृषिविधिः सहितेषु विभिन्नप्रकरणेषु विपक्षस्य कोलाहलकारणेन बाधितं लोकसभायाः कार्यजातं सममेव राज्यसभायाः कार्यजातम् आदिनं स्थगितं। लोकसभायाः उपवेशनस्य आरम्भे एव कांग्रेस, तृणमूल कांग्रेस, DMK, अकालीदल, राष्ट्रवादी कांग्रेस पार्टी, वामदलानि समेत्य अन्यदलानां सदस्याः प्रशासनं विरुद्ध्य उद्घोषान् उद्घोषयन्तः मध्ये सदनं प्राप्ताः। लोकसभाध्यक्षः ओम बिर्ला कोलाहलमध्ये प्रश्नकालं चालयितुम् अपि प्रयत्नम् अकरोत्। पुनरपि विरोधं कुर्वन्तः सदस्याः पुनर्पुनः सदनस्य कार्यं समुचितरीत्या चालयितुं विनिवेदितवन्तः। राज्यसभायामपि कोलाहलविषये समाना स्थितिः अवर्तत। राज्यसभायां विगतदिने मातृत्वनिर्धारणसम्बद्धविधेयकद्वयं, तत्रैव लोकसभायामपि उच्चतमन्यायालयसम्बद्धविधेयकं पारितम्। लोकसभायां पर्यावरणसम्बद्धाः विशेषचर्चाः अपि अभूवन्। एतद्वार्ता संस्करणमिदानीं सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।